one message also comes. Om Vakratunda Mahakaya Suryakoti Samaprabha Nirvignam Kurume Deva Sarvakaryeshu Sarvada Saraswati Namastubhyam Varade Kamarupini Vidyarambam Karishyami Siddhir Bhavatu Me Sada. Om Sahana Bhavatu Sahanao Bhunaktu Sahaviryam Karavavahai तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम श्री गुरुभ्यो नमः। चलो अद्यतन वर्गस्य आरम्भं कुर्मः। ओके, पुस्तकं प्राप्तं वा? आम महोदय। न आम न कति न प्राप्तवन्तः? शिक्षा न शक्नोमि महोदय। किमस्ति? शिक्षा मम शिक्षा पुस्तकमस्ति। तदेव केवलं शिक्षा पुस्तकविषये अहं पृच्छामि। अन्यतो एक्स्ट्रा प्राक्टिस् कृते अस्माकं मार्गदर्शनपुस्तकं तु शिक्षा पुस्तकं तत् प्राप्तं चेत् चलति, न प्राप्तं चेत् अपि चलति। ओके, चिन्ता न, किं कुत्रापि चिन्ता विषयं नास्ति। कारणम् अहं तु विना पुस्तकमपि पाठयितुं शक्नोमि, तत्र समस्या नास्ति। अतः यदा वयं पश्यामः प्रति किं पाठे के एकनिमिषं, मम उपनेत्रं कुत्र अस्ति? प्रतिपाठे अहं चिन्तयामि 9 शिक्षकाः सन्ति। सर्वं दृश्यते वा? किं कंप्यूटर मध्ये सर्वं दृश्यते वा? On your computer are you able to see everyone? No, I see 1 2 3 4 5, that's it. And you are big spotlight. Okay, so can you go at the top? And there is a speaker view, gallery view. You can click on that right side, top right side. View. Gallery view. One crown is there. Make it gallery view. Okay. Now I can see everybody, but many of them are just names, Yeah, because they have not turned on their videos. Turned on the video. Okay, fine. Doesn't matter. Okay. इदानीं परिशीलनं कृतवन्तः वा पुस्तकस्य? न? किं पुस्तकं महोदय? शिक्षा पुस्तकं। शिक्षा This one. शिक्षा पुस्तकं, तदेव। अथ यदा भगवद्गीता अस्ति तदपि किञ्चित् हस्ते स्थापयन्तु अथवा पार्श्वे स्थापयन्तु। पार्श्वे स्थापयन्तु। अनन्तरं पश्यामः किमर्थम् अहं वदामि इति। अतः अस्माकं शिक्षा स्तरे कृदन्तम् इति दत्तम् अस्ति, परन्तु कृदन्तविषये केवलं शतृशानच् अस्ति। ओके, व्याकरणं शतृशानच् एव अस्ति। अनन्तरं किञ्चित् सतिसप्तमी विषये अपि अस्ति। तदनन्तरं द्वितीय किं सबटाइटल अस्ति पदसंग्रह, अनन्तरं प्रहेलिका, सुभाषितं, काव्यकथा, कथाद्वयम् अस्ति, शिशुपालवधं, किरातार्जुनीयम् इति कथाद्वयम् अस्ति।
अनन्तरम् अन्वयरचना अस्माकं भगवद्गीतायाः श्लोकाः केवलं प्रथम अध्यायस्य केचन श्लोकाः सर्वं न अनन्तरं हल् सन्धि विसर्ग सन्धि तत् बहु इंट्रेस्टिंग अस्ति ओके अनन्तरं लौकिकन्यायः लौकिकन्यायः इत्युक्ते अस्माकम् अस्ति न मर्फीस् लॉ किञ्चित् समानम् इति वक्तुं शक्नुमः कारणं तत्र किमपि किं कोरिलेशन् नास्ति न्यायः एवम् अस्ति परन्तु न्यायस्य किं कथम् अहं वक्तुं शक्नोमि आङ्ग्लभाषायामपि न जानामि ओके रीजन् नास्ति अनन्तरं संग्राह्य विषयाः भवन्तः किञ्चित् चिन्तनं कृत्वा वदन्तु सर्वं वर्गे पठनीयं वा पठित्वा अत्र किञ्चित् किं चर्चां कुर्मः कथं करणीयम् एतस्मिन् विषये चिन्तनं कृत्वा सूचयन्तु ओके अद्य अहं चिन्तितवती किञ्चित् पुनरभ्यासं कुर्मः कस्मिन् विषये अस्माकम् अस्ति न सन्धि विषये सन्धि सर्वे जानन्ति स्वरसन्धि महोदय स्वरसन्धि स्वरसन्धि परन्तु सन्धि इत्युक्ते किं तस्य किं कथं वदामि बैकग्राउंड सन्धि विषये किञ्चित् पीठिकारूपेण किमपि जानन्ति वर्गस्य मेलनं सन्धि इति मेलनं वर्गस्य मेलनं वर्गस्य न वर्णस्य वर्णस्य मेलनं ओके वर्णमेलनं वर्णमेलनं किं अतः सन्धि वर्णमेलनम् इदानीं किम् अस्ति अस्माकम् एवमेव अहं पृच्छामि अस्माकं प्रथमश्लोकः अस्ति न भगवद्गीतायाः धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय वर्णमेलनं भवती उक्तवती प्रथमश्लोके किमकुर्वत तत्र पश्यन्तु वर्णमेलनम् अस्ति वा न सन्धि अस्ति वा न चिन्तयन्तु नास्ति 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 का वदति अस्ति अस्ति नास्ति ओके हस्तम् उपरि कुर्वन्तु अस्ति के वदन्ति अस्ति इति repeat the word please could you repeat the word एकवारं पुनर् उच्यतु महोदय पुनः पृच्छामि अत्र किमकुर्वत अहं लिखामि तदा अधिकं क्लियर् भवति अस्ति सन्धि अस्ति किमकुर्वत इति ओ महोदय gallery view for yourself you can make it a gallery view if you want to see everyone's face. I have the names here. Yeah, you can click on the crown. Names I have. You can click on the crown, right, top right.
Again, that same thing. Yeah, same thing. Same thing, same thing. Because Same thing. we wanted to see your blackboard, so we Ah. have made it big. Okay, so you have made it, what is it, whatever it is. Okay, I can retain this. Huh? Yes. Yeah, you can No read problem it. for you all. Huh? No, Mahodaya. Okay. Hey, then for me it is comfortable. इदानीं किमकुर्वत सञ्जय इति लिखितम् अस्ति. इदानीं पश्यन्तु सम्यक्तया किमकुर्वत वर्णमेलनम् अस्ति वा न? नास्ति. Asti. अस्ति. अस्ति सन्धि अस्ति वा न? अस्ति Asti. परन्तु सन्ति नास्ति. Sandhi Sandhi nasti. nasti. Sandhi नास्ति. Oh, Sandhi. Sandhi nasti. Sandhi nasti. सन्धि नास्ति. नास्ति. पश्यामः किमर्थं द्वयमपि किम् उत्तरद्वयम् अहं प्राप्नोमि. इदानीं यदा किमकुर्वत ओहो एकनिमिषम् अनिल कार्तिक इंदु नो 1 मिनिट कस्य नाम अहम् आह्वयामि इदानीं पर्यायेण आह्वयामि अनिल अनन्तरं कार्तिक अपि अनन्तरं जानन्ति मोहिनी मोहिनी वर्णविच्छेदं करोतु. Kim akurvata. वर्णविच्छेदम् इत्युक्ते किम्? Padaha vichhedanam. Pada vichhedanam. न न न पदविच्छेदनं न वर्णविच्छेदनं. वर्णविच्छेदनं. You mean the letters? ओके फाइन प्रथमं पदविच्छेदनं करोतु. चलति. Kim akurvata. किम्? ओके Akurvata. किम्? Akurvata. ओके किमकुर्वत किम् सञ्जय. अकुर्वत यावत् पर्यन्तं समस्या नास्ति. इदानीं वर्णविच्छेदनं कुर्वन्तु. Kakara, ikara. कस्मिन् भागे अत्र वा अत्र? Puna prashnam pruchati. एतदस्ति प्रथम किं पदम् अथवा प्रथम शब्दं शब्दः. अत्र पदविच्छेदं कृत्वा वयं लिखितवन्तः. ओके द्वयोः भागयोः वर्णविच्छेदं वयं करिष्यामः. तदनन्तरं परिशीलनं कुर्मः सन्धि अभवत् वा न. ओके मोहिनी महोदया इदानीम् अस्मिन् भागस्य वर्णविच्छेदनं करोतु. Kakara, ककार ikara, इकार makara, कार akara, अकार kakara, ukara, उकार ऋकारः. refa, रेफः refa, रेफः vakara, वकार रेफः. अकार. अकार. akara, अकार takara, akara. अकार. ओके तकार. यावत् पर्यन्तम् अवगतं सम्यक्तया एतदस्ति अवगतम्. एकनिमिषं. ओके एतस्य वर्णविच्छेदनम् अत्र अस्ति. इदानीं द्वितीयभागं कः करोति का करोति मोहिनी रुक्मिणी. भवत्याः नाम अग्रे आगतं. ओके रुक्मिणी भवती वदतु अस्मिन् भागस्य वर्णविच्छेदम्. किम् अकुर्वत? I am not fluent in Sanskrit, but makara plus द्रष्टुं शक्नोति? akara. So that is it's written as ma.
Now, 1 minute, huh? Kim So atra no sandhi, but आरम्भं करोतु पुनः kakara, ikara, plus makara. Kakara, Yeah. ikara. Then ओ अहं शार्ट् एण्ड् टैपिस्ट् नास्ति किञ्चित् मन्दं मन्दं Yeah, वदतु ककार इकार अनन्तरं makara, makara. Okay. You're breaking up, Mahodaya. I can't even hear you. Makara. Oh, Anil, I am Yeah. breaking. Then No. that is No, Mahodaya. for me. I No, don't. we are okay. We are able to hear. Yeah, Okay. I think some internet. ककार इकार Oh, okay. Maybe it's my problem. I don't know. तदनन्तरं Anyway. अकुर्वत It's akara, akara, अकार akara, akara. अनन्तरं Another kakara, kavarga, kavarga, and then rikara. No, ukara, ukara. ककार Ukara. तदनन्तरं रेफ Akur. So akara, ukara, ukara, उकार ओके ukara. अनन्तरं Then repa, रेफ repa, bakara, पकार repa, bakara, akara, अकार takara, तकार akara. No, takara, takara, akara. अकार इदानीं परिशीलनं कुर्मः किम् अस्ति इक्वल् इक्वल् अस्ति वा भिन्नम् अस्ति ककार ककार गतम् इकार इकार गतम् मकार मकार गतम् अकार अकार गतम् अकार ककार गतम् उ रेफ रेफ व अ त अ अतः किमपि No sandhi. Sandhi nasti. समानं समानम् अस्ति अतः सन्धि अस्ति वा न Sandhi nasti. Asti. Aham चिन्तयामि अस्ति. किं प्लस् अनुस्वार. अत्र Sandhi यदा nasti. वयं परिशीलनं Sandhi nasti. कुर्मः, Mahodaya. Sandhi nasti. See, यदा अहं मा एवं लिखामि द्रष्टुं लेखने शक्नुमः it's न समाना परन्तु उच्चारण न अत्र समाना अस्ति. मनसि सन्ति. समस्या अस्ति तस्मिन् विषये वयं पश्यामः मा दृश्यते वा न अथवा बहु अधः गतम् अधः Now it's clear. That is- मकारस्य पद वर्णविच्छेदनं यदा वयं कुर्मः किं किम् अस्ति मकारे M plus A. मकार मा M A. अधिकम् अकार Akara. तदा एव म उच्चारणार्थं सम्यक् भवति अकारस्य स्थाने यदा अहं मि इति लिखामि अतः अत्र किं लिखामि इकार ओके एतत् अस्ति गुणिताक्षरम् या एनीबडी वांट्स टू आस्क एनीथिंग यावत् पर्यन्तम् अवगतम् ओके अवगतम् Mahodaya, are you saying that there question is a sandhi or there is no sandhi? I'm sorry, I didn't. that is what I'm coming to. I'll show you another example. Don't worry. Okay. Okay. एतस्य समाधानम् अभवत् महोदय भागद्वयम् अस्ति द्वयोः भागयोः अभवत्, समान समान अक्षराणि सन्ति वर्णानि सन्ति अतः किमपि व्यत्यासं नास्ति ओके इदानीम् इतोपि अन्य वयं पश्यामः
Mahodaya, Sandhi asti chet, the letters will change, right? When the two letters join, then it will get replaced with another letter. ओके तदेव वयं पश्यामः हा अग्रे अग्रे स्तरेण गच्छामः तदा अवगमनं किञ्चित् सम्यक् भविष्यति तदा किं भवति प्रश्नस्य उत्तरं सम्यक्तया प्रूव् कर्तुं शक्नुमः ओके यत्किमपि संस्कृतभाषायां वक्तव्यं प्रूफ् सहितं वक्तव्यं तदा अन्यः किमपि प्रतिप्रश्नं न प्रष्टुमेव शक्नुवन्ति ओके they can't attack you you're already on the attack spree okay एतत् अस्ति संस्कृतभाषायाः महत्त्वम् okay बहु ऊर्ध्वम् अस्ति महोदय किञ्चित् उपरि करिष्यामि गृहं गच्छति ओके अनन्तरम् अन्यस्मिन् भागे गृहं गच्छति ओके अवगतम् इदानीं पश्यामः समानमस्ति वा न समानमस्ति न महोदय अनुस्वारम् अस्ति तत्र Sandhi asti, ग anuswara. इति कारणार्थं first one is right I think the second one is not समानं नास्ति Sandhi Merged is in the should not be first one and second one be has. followed by swarna First one has Sandhi, अनुस्वार नियम second one has no Sandhi. okay okay Anuswara अनुस्वार सन्धि तत्र अनुस्वार सन्धि ओके इन्दु कुत्र अस्ति महोदय आं भगिनि वदतु अस्मिन् भागे के वर्णाः सन्ति ग गकार गकार ऋकार ऋकार हकार हकार अनुस्वारम् अनुस्वारम् केवलम् अनुस्वारः अकारम् अनुस्वारम् अकार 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 ओके अकार अस्ति अत्र अन्यथा वयम् उच्चारणं कर्तुं न शक्नुमः अनन्तरं गच्छति तत्र गकार गकार अकार गकारानन्तरं किम् उक्तवती अकार अकार चकार चकार छकार छकार अकार अकार तकार तकार इकार इकार ओके अस्मिन् भागे इन्दु अनन्तरं रीमा Yeah, I'm here. वदतु Which one? The second गृहं गच्छति Gakara, गकार Rakara, ऋकार Hakara, हकार Akara, अकार Makara. मकार And the next word is Gakara, गकार Akara, अकार Chakara, चकार Chakara, छकार Akara, अकार Takara, तकार
Ikara. इकार हा। इदानीं यदा वयं पश्यामः हा, भिन्नमस्ति वा न हा? ग ग गतम् अत्र भिन्नमस्ति अनन्तरं ग अ च क ओके हा पश्यन्तु अत्र अम् अस्ति अत्र अकार मकार एवम् अस्ति ओके हा अतः समानम् अस्ति वा भिन्नम् अस्ति Bhinnam. भिन्नं हा ओके भिन्नम् ओके इतोपि उदाहरणं किम् आवश्यकं पुनः इतोपि अन्य उदाहरणम् अस्माकं तु भगवद्गीता अस्ति एव न भगिनी गृहम् आगच्छति हा if it is गृहम् आगच्छति ओके अत्र एव गृहम् आगच्छति पश्यामि एकः प्रश्नः अस्ति उमाजी एकः प्रश्नः अस्ति अम् अनुस्वारः मकारः अस्ति किल अनुस्वार कस्य स्थाने आगच्छति मकारस्य स्थाने स्थाने अनुस्वारं वयं लिखामः ओके कंडीशन सैटिस्फाइड तदा एव अनुस्वारस्य आगमनं भवति मनसि एतत् स्थापयन्तु इदानीं जयन्ती महोदया तु गृहम् आगच्छति तत् स्थाने मकारः अस्ति न ओके हा अत्र एकनिमिषम् अहं मार्जयामि अन्यथा आ लिखितुं न शक्नोमि आगच्छति हा जयन्ती जयन्ती इदानीं वद Yes. शुद्धं वा अशुद्धम् अशुद्धं गृहम् आगच्छति एवं लिखामि शुद्धं वा अशुद्धम् अशुद्धं अशुद्धं किमर्थम् पूर्णतया लेखनीयं लेखनीयं किमर्थं पूर्णं न लेखनीयं पदं the following padam पदं स्वरम् अस्ति चेत् पूर्णतया लेखनीयं यदा मकारानन्तरं स्वराक्षरः अस्ति चेत् मकारस्य मकारम् एव तिष्ठति अनुस्वारे परिवर्तनं न भवति ओके एतत् अहं मार्जयामि अनन्तरं मकारस्य स्थानं मकारस्य स्थानं तत्र एव तिष्ठति परिवर्तनं न भवति अनुस्वारे परिवर्तनं कदा भवति यदा अग्रिम अक्षरं हलन्त शब्दः अस्ति चेत् हल् वर्णः अस्ति हल् वर्णः अस्ति चेत् अनुस्वारः मकारस्य अनुस्वारे परिवर्तनं भवति ओके यावत् पर्यन्तं किम् अवगतं स्मरणे पुनः आगतं आम् इदानीं पश्यन्तु तस्याः गृहम् आगच्छति अत्र अहं कथं लिखामि गृहमागच्छति अत्र अहं गृहम् आगच्छति किमर्थं हलन्तमकारस्य आकारेण सह मेलनं भवति चेत् पूर्णमा इति भवति गुणिताक्षरं पदच्छेदं करोमि चेत् अत्र किं भवति अत्र पदं भिन्नमस्ति न गृहम् आगच्छति ओके अनन्तरम् अत्र किम् आगच्छति गृह अत्र किम् आगच्छति
वदतु वदतु जयति come on. कुत्र भगिनी अहं न ऐ डिडन्ट् अंडर्स्टैण्ड न दृश्यते न दृश्यते इदानीं गृहमागच्छति ओके इदानीं अत्र तु समाधानं प्राप्तवन्तः अस्तु अस्तु अत्र किं परिवर्तनं करणीयं गृह अत्र एव अद्य एव ह कप्रमा म प्लस आ प्लस् आम् इदानीं पश्यतु गृहं अत्र एक अकारः गतं गृहं ह प्लस आ एकनिमिषं हकारानन्तरम् अकारः अस्ति न रैट् अस्तु तत्तु वयं न लिखितवन्तः इदानीं मकार आकार अन्ये सर्वे समाना आम् ओके अतः इदानीं वदतु समानम् अस्ति वा भिन्नम् अस्ति समानम् अस्ति अतः गृहम् आगच्छति अस्मिन् वाक्ये सन्धिकार्यं नास्ति परन्तु गृहं गच्छति तस्मिन् वाक्ये सन्धिकार्यम् अस्ति अवगतम् ओके इदानीम् इतोपि एकं स्वीकुर्मः सन्धि अस्ति वा न एतस्य निर्णयं बहु किम् आवश्यकम् भगिनी गृहं प्लस आगच्छति गृहमागच्छति इत्युक्ते सन्धि अस्ति खलु गृहमागच्छति गृहं प्लस आगच्छति गृहमागच्छति becomes a new क्षम्यताम् हम आगच्छति तत्र किम् अभवत् वर्णमेलनम् अभवत् ओके हलन्त वर्णेन सह यदा वयं स्वरं योजयामः तदा केवलं गुणिताक्षरं भवति सन्धि नास्ति सन्धि कदा वयं वक्तुं शक्नुमः सन्धि अत्र अस्ति अत्र नास्ति कदा वक्तुं शक्नुमः एतस्य विषये किञ्चित् चिन्तनं कुर्मः ओके ओके इदानीं पाण्डवाश्चैव अत्र अस्ति पाण्डवाश्चैव इति ओके एतस्य वर्णविच्छेदनं कोऽपि कर्तुं शक्नोति न वर्णविच्छेदनं पदविच्छेदनं सुनीता वदतु अन्म्यूट् पाण्डवाः च एव अनन्तरं च एव ओके यावत् पर्यन्तम् अवगतं किञ्चित् किञ्चित् कारणम् अत्र विसर्गसन्धि अपि अस्ति वृद्धि यान्तावान्ता इति वृद्धि सारी पश्यामः मन्दं मन्दं गच्छामः ओके इदानीं यदा अहं वर्णविच्छेदनं करोमि द्वयोः भागयोः के वर्णाः मम हस्ते आगच्छति ओके कः करोति का करोति अमिता अन्ये जनाः राममूर्ति ओके अमिता अनन्तरं राममूर्ति अमिता कुत्र अस्ति वदतु पकार पकार आकार
आकार नकार, नकार डकार, डकार वकार, पाण्ड पाण्डवा अस्ति वा पाण्डवा, हा। वकार, अस्ति अकार, अकार अकार, वकार लिखामि अकार महोदय, हा? अकार अस्ति मध्ये। अकार अस्ति अन्यथा अहं द पूर्णतया वक्तुं न शक्नोमि एवं वदामि ओके अनन्तरं वकारानन्तरं वकार, आकार, आकार विसर्ग अहं न जानामि विसर्ग, न वयं तु विसर्ग। अन्तिमभागे स्मः विसर्ग वदामि वा न? एकनिमिषं वयं एतस्य वर्णविच्छेदनं कुर्मः एतस्य विषये चिन्ता एव मा करोतु आं महोदय। केवलं प्रथम किं पदं वदामः वा यत्किमपि ओके चकार, अनन्तरं शकार, शकार अनन्तरं चकार, चकार तावत् पर्यन्तम् एव गच्छामः इदानीं भागम् अनन्तरं कुर्मः चकार अनन्तरं चकार, ऐ इत्युक्ते च ओके ओके ऐकार ऐकार, ओके ऐकार, तावत् पर्यन्तं पश्यामः आम्, ओके सम्पूर्णं करोतु अनन्तरं वदामि वकार, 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 वकार अकार, अकार ओके आम्, वर्णविच्छेदनं पाण्डवाश्चैव एतस्य पदस्य एतदस्ति ओके इदानीं राममूर्ति महोदय पाण्डवाः च एव पकार पकार आ पा किमभवत् पाण्डवाः इप् आ आकार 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 नकार आकार योजयामः कस्मिंश्चित् वर्णेन सह कार शब्द योजयामः चेत् केवलं एकमेव वर्णस्य उच्चारणम् अथवा अवगमनं भवति तत्र यदा अहं वकार वदामि केवलं व हलन्त परन्तु यदा अहं व इति वदामि तत्र व हलन्त अकार योजयित्वा ओके अस्तु इदानीं पाण्डवाः तत्र प आकार आ मूर्धन्य न मूर्धन्यणकार इण् इण् पाण् ढ इड् ढ इड् डकार वदतु न इड्डमा वदतु पाण् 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 ढ डकार ढकार डकार ड यदा अहं पूर्ण ड उच्चारणं करोमि तत्र अकारं अकार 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 पाण्ड यावत् पर्यन्तं भवान् पाण्ढ आगतवान् इदानीं वा वा इव आ वकार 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 अनन्तरं आ कार शब्दं योजयित्वा वदतु अकार किमपि अवगच्छामि अनन्तरं एक शब्दं पूर्णं पूर्णं भवति ओके पाण्डव यावत् पर्यन्तं सम्पूर्णम् इदानीं शैव अपि अस्ति न
एकनिमिषम् अत्र किञ्चित् शुद्धम् तृतीयवाक्यं च च प्लस आ अकार अत्र अस्ति न वयम् इच् प्लस अकार पाण्डवा परन्तु वाः अस्ति विसर्गम् ओ पाण्डव पाण्डवाः अनन्तरं पाण्डवाः इच् प्लस अकार चकार चकार अकार अकार एव ऐ वा आ एकनिमिषम् ऐ कथम् एव अस्ति न ऐ ओ सॉरी ये एकार वकार प्लस अकार प्लस आकार अकार आकार न आकार ओ अकार एवम् अस्ति आ नास्ति तत्र आ अस्ति ओके या इदानीं कः का करोति रीमा समाप्तं गीता कुत्र अस्ति नाम तो दृश्यते गीता अन्म्यूट् कृत्वा वदति वा ओके गीता नास्ति जयन्ती Mahodaya, I have told you, I have logged in from 2 places. who's speaking I have logged from 2 places. So, okay Jayanti here also there Same are Jayanti, I did the same Jayanti. okay Kartikeyan who's Kartikeyan N Kartikeyan janadvayam asti va atra आम् महोदय कार्तिकेयन् अन्यत्र Kartikeyan भिन्ना भिन्नं कार्तिक भिन्नं ओके कार्तिकेयन नमस्ते महोदय नमस्ते इदानीं परिशीलनं करोतु द्वयोः भागयोः वदतु पाण्डवाश्चैव पाण्डवाः च एव ओके पाण्डवाश्चैव पाण्डवाः च एव इदानीं वर्णविच्छेदन भागे किंचित अधिकं दृष्ट्वा वदतु कुत्र कुत्र असमानता अस्ति पूर्वपदे उत्तरपदे योजनं कर्तुं योजनं कृत्वा वयं एकं पदद्वयम् अस्ति आ इति पूर्वभागे अस्ति उत्तरभागे आहा ओके अत्र समाप्तं अत्र आकारस्य स्थाने अस्ति ओके अस्ति विसर्गः अनन्तरं दृश्यते अनन्तरं वदतु अनन्तरं शकारः अस्ति पूर्वभागे चकार तु समानम् अस्ति तत्र समस्या नास्ति तदनन्तरं किम् अस्ति शकारः अस्ति पूर्वं शकारः नास्ति अत्र अतः विसर्गस्य स्थाने आकार तु समानम् अस्ति परन्तु यदा अहं केवलं विसर्गं पश्यामि तत्र विसर्गस्य स्थाने पूर्वपदे शकारः अस्ति ओके तदेव भिन्नं आकार तु समानम् अस्ति परन्तु विसर्गस्य स्थाने शकारः अस्ति ओके अनन्तरं च चकारः चकार समानम् अस्ति अनन्तरं अकारः ऐकारः अकार ओके इदानीम् एकं तु अस्ति ऐकारः अत्र अकारः प्लस एकारः
बहु सम्यक्। अतः अकारः प्लस् एकारः एतस्य स्थाने एकः ऐकारः वर्णः अस्ति ऐकारः। ओके, अन्ये तु समानाः एव। समानाः। ओके, अतः किं किं वयं दृष्टवन्तः? अत्र पूर्वस्मिन् पदे शकारः अस्ति, परन्तु आकारः विभजनं कुर्मः चेत् विसर्गः आसीत्। अनन्तरं वदतु। ऐकारस्य स्थाने अकारः प्लस् एकारः वर्तते। ओके, अकारः प्लस् एकारः वर्तते इत्युक्ते अकार एकारयोः स्थाने ऐकारस्य आगमः। विसर्गस्य स्थाने शकारस्य आगमः। ओके, अवगतं यावत् पर्यन्तम्? अवगतं भगिनि। ओके, अन्ये जनाः किमपि प्रश्नः अस्ति वा? अतः ओके, इदानीं केचन उदाहरणानि वयं पश्यामः। अतः इदानीं यावत् पर्यन्तं किं ज्ञातवन्तः? यदा वयं वर्णविच्छेदनं कुर्मः द्वयोः भागयोः, तदा ज्ञातुं शक्नुमः सन्धिकार्यं कृतं वा न कृतम्। एतत् मनसि सम्यक्तया स्थापितमस्ति? ओके ओके, प्रथमकार्यं तु अस्माकं किं दर्शने यदा वयं पश्यामः तदा ज्ञातुं शक्नुमः किमपि परिवर्तनम् अभवत् वा न अभवत्। अभवत् चेत् सन्धि अस्ति, न अभवत् चेत् सन्धि नास्ति। ओके, एवं वयं दृष्टवन्तः। इदानीं किञ्चित् अग्रे गच्छामः। अहं केचन गच्छन् अस्ति, अहम् उदाहरणानि लिखामि। गच्छन् अस्ति, गच्छन् अस्ति। एतस्य परिशीलनं कुर्मः। ओके, परिशीलनं कुर्मः। अहं तु बेस् बिल्डिंग करोमि इदानीं। कारणं वयं केवलं स्वरसन्धि कृतवन्तः गत परीक्षायां। यदा अस्माकं बेस् बहु सम्यक् अस्ति चेत् किं व्यञ्जनसन्धि विसर्गसन्धि विषये अधिकं समस्या न भविष्यति। ओके, मम मनसि एवम् अस्ति, पश्यामः। ओके, इदानीं कस्य पर्यायः? जयन्ती समाप्तं। महोदय, कार्तिक महोदय, भवतः नाम तु अहं न आहूतवती एव। अच्छा, ओके, कार्तिक अनन्तरम् अनिल। अस्तु महोदय, वदतु। गच्छन् प्रथमतः गच्छन् अस्ति। गकारः अकारः चकारः छकारः अकारः नकारः अकारः पुनः अकारः सकारः किमर्थं सन्देहः अस्ति? सन्देहः नास्ति। तकारः इकारः एतत्तु अस्माकं किं पूर्वभागे अस्ति।
इदानीम् उत्तरभागे अनिल महोदय वदतु। गकार, गकारः, अकार, अकारः, चकार, चकार, छकार, चकार, अकार, अकार, नकार, मकार, नकार, पुनः नकार, आकार, आकार, सकार, सकार, तकार, पकार, अकार, इकार, इकार। अहं तु विस्मृतवती तत्र इ मात्रा आपणी। ओके, गच्छन् अस्ति। ओके, अतः अत्र आ नास्ति। मम दोषः। ओके, शुद्धीकरणं कृतवती। ओके, इदानीम् अनिल महोदय भवान् एव परिशीलनं करोतु किम् अभवत्। अस्तु महोदय। गकार, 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 अकार, अकार, चकार, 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 गतं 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 अकार, अकार, नकार, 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 नकार एव गतम्। नकार नकार गतम्। ओके, नकार अधिक एव, द्वितीय पदे नकार अधिक एव, अन्य सर्वे समानाः। समान एव। ओके, अकार अकार अकार। ओके, इदानीं भवतः मनसि किम् आगच्छति? सन्धि अस्ति वा नास्ति? कस्य स्थाने किम् अभवत्? नूतनवर्ण आगच्छति। नूतनवर्णः आगच्छति। ओके, कस्य स्थाने? न स्थाने। न जानामि। महोदय, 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 In between. so it's an additional gunitakshara. Gunitakshara eva plus a. एकनिमिषम्, दीर्घ akara. एकमेव So it's नकारः gunitakshara अस्ति। only. अत्र नकारद्वयम् अस्ति, अतः गुणिताक्षरं कथम्? Yeah, but this itself, the द्वितीय pada na shuddham. I don't think so. द्वितीयं पदम् एकमेव अशुद्धम् अस्ति। अशुद्धं नास्ति। I think so. Amani. पश्यन्तु, Amani akara. अत्र किम् अस्ति? नकारानन्तरम् अकारः अस्ति। नॉर्मली किं वयं कुर्मः? न प्लस अ पूर्ण न लिखामः। सत्यं? परन्तु अस्मिन् सन्दर्भे नकार plus hrasva akara. एकः अधिकं नकारः स्थापितवन्तः। ओके, अधिकतया hrasva. नकार अधिकं स्थापितवन्तः। I keep saying okay, but ओके, why? एतत् But why? कार्यम् अस्ति, अतः एतस्य नाम अस्ति। Why did you write that? Etan nasti. Oh, gachan. ओके, अवगतं यावत् पर्यन्तम्? Mahoday, Can you please repeat? which because, type of we sandhi cannot will- hear you. Mahoday, which type of sandhi it is? No, we are not going into which type of sandhi. अत्र वयं किं परिशीलनं कुर्मः? प्रथमं सन्धिकार्यम् अभवत् वा न अभवत्? कथं वयं जानीमः? यदा किमपि परिवर्तनम् अस्ति तदा वक्तुं शक्नुमः सन्धिकार्यम् अभवत्। ओके, यावत् पर्यन्तं सम्यक्तया मनसि स्थापितम् अस्ति? अतः अत्र वयं किं पश्यामः? गच्छन् अस्ति। सामान्यतया केवलं गच्छन् अस्ति एव लिखामः। गच्छन्नस्ति। सामान्यतया एवं लिखामः, परन्तु न लिखितवन्तः, एवं लिखितवन्तः। ओके, अतः अत्र
एकस्य नकारस्य स्थाने नकारद्वयं स्थापितवन्तः। अवगतम्? Is there any specific rule for why we do the two half na instead of one full na? अनन्तरं पश्यामः. When we learn other sandhis, all these will come in. Okay. Currently, what we are trying to understand is किमस्ति? सन्धिकार्यम् अभवत् वा न अभवत्? केन मार्गेण सन्धिकार्यम् अभवत्? ओके. अत्र सन्धिकार्यम् आगम मार्गेण अभवत्. कथं वक्तुं शक्नुमः? यत्र नकारः न आसीत् पूर्वस्मिन् भागे, उत्तरस्मिन् भागे नकारः आगतम्. एक्स्ट्रा फलो. ओके. अतः सन्धि. एकम् महोदय मम एकं प्रश्नः. गच्छन् अस्ति इति पदं पुनः वदतु. गच्छन् अस्ति. I can't see the board. Yeah. No, the second the padam gachan asti iti padam va. I mean, what's the meaning? It gachan asti padadvayam. Gachan asti. It's just gachan asti padadvayam. अत्र वयं मेलनं कृतवन्तः, सन्धिकार्यं कृतवन्तः, अनन्तरं सन्धिकार्यं कृतवन्तः, तदनन्तरं यत् पदम् आगतं तदस्ति गच्छन्नस्ति. ओके. यावत् पर्यन्तं समाधानम्? Okay. Okay. So beginning, the last gachan asti which you have written, that is wrong. The last one. Wrong. Yeah. It's wrong. एकनिमिषं. अत्र किमर्थं? कारणं गच्छन् अस्ति एवं वयं न कर्तुं शक्नुमः, एवं लिखितुं शक्नुमः. तत्र समस्या नास्ति. यदा द्वयस्य एकत्रीकरणं करणीयं चेत् तत्र रूल्स् सन्ति. यदा रूल्स् न स्वीकृतवन्तः, we don't follow the rules, तदा अशुद्ध मेलनं वयं कुर्मः. तत्तु संस्कृतभाषायां कदापि न स्वीकृतं भवति. Okay? We will learn slowly. Don't worry. We have got one full year. मन्दं पठामः. कारणं यत् किमपि पठितम् अस्ति तत् मस्तिष्के स्थापितं भवितव्यम्. अन्यथा तत्र तस्य पुनः उपयोगं कर्तुं न शक्नुमः. ओके. पुनः एतस्य उपयोगं कर्तव्यम्. अतः मनसि तु स्मरणे स्थापितव्यं. कथं? मन्दं. I have a question. What is the rule that we applied here? What is the rule that we applied? Don't worry about the rule right now. Okay. Right now we are in the process of discovering whether a sandhi has happened or not. Point number 1. Point number 2. Why can you say, or why can you sort of discover that a sandhi karyam has taken place? Okay. Okay, just analysis. And just analysis. We will work on this aspect today, and I hope I managed to finish it. There are another 2 more points I have to do. Okay. Now I take Nara. I think this all of y'all will be very comfortable with. Nara plus Indra is equal to okay. वर्णविच्छेदनं कः करोति वा का करोति? कृतिका. नकारः
एकनिमिषं न आरम्भं करोतु नकारः अकारः अकारः अ अकारः ऋकारः रेफ हा यदा रेफ। ऋकारः वदति चेत् किं भविष्यति अ आ इ ई उ उ ऋ ऋ तत्र गच्छति हा अतः भिन्नं रेफः किं व्यञ्जनं ऋ स्वरः ओके एवं भवति अतः रेफः अनन्तरम् अकारः अकारः इकारः कारः नकारः नकारः दकारः दकारः रेपः पुनः रेफः अह अह ओके अनन्तरं विसर्गः ओके इदानीं कश्चन कृष्ण सीताराम महोदय सीताराम अत्र तु कृष्ण लिखितम् अस्ति अतः अहं कृष्ण एव आह्वयामि ओके महोदय इदानीं नरेन्द्र विषये वदतु महोदय नरेन्द्र रेफा न दृश्यते नरेन्द्र बोर्ड मध्ये रेफा न दृश्यते विस्मृतवती द्वितीयपदे ओके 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 एतत् मम दोषः ओके वर्णविच्छेदनं कर्तुं कुर्मः चेत् तस्मिन् समये तु दोषः तु प्रकटीकरणं भविष्यति ओके ओके कृष्ण महोदय वदतु नरेन्द्रः नकारः नकारः अकारः अकारः रेपः रेफः अकारः अकारः कुत्र अस्ति नरेन्द्रः एकारः ओके एकारः नकारः अकारः दकारः ओय महोदय दकारः दकारः ऋकारः दकारः रेपः रेफः अह अकारः अनन्तरं विसर्गः ओय विसर्गं सम्यक् पश्यतु ओके इदानीं कुत्र भिन्नता अस्ति एकारः एकारः कुत्र एकारः आगतम् अकारः इकारः अकारः इकारः स्थाने एकारः आगतम् अन्ये सर्वे समानाः अनन्तरं किम् ओके केवलम् अत्र परिवर्तनम् अभवत् अवगतं यावत् पर्यन्तं अतः अकार एकार स्थाने क्षम्यताम् अकार इकार स्थाने एकारः आगतम् ओके एतस्य नाम किम् आदेशः ओके आदेशः एकस्य अथवा द्वयोः स्थाने अन्य कोऽपि आगच्छति चेत् तदस्ति आदेशः पूर्वस्य उदाहरणे वयं किं दृष्टवन्तः कुत्रापि परिवर्तनं न अभवत् केवलम् एकः मनुष्यः अधिकम् आगतवान् तदस्ति आगमः अतः आगमः आदेशः शब्दद्वयं स्थापयन्तु मनसि इदानीं तृतीयं कार्यं यावत् पर्यन्तम् अवगतं समस्या अस्ति प्रश्नः अस्ति न
Okay. Can you repeat again, please? You said agama and the second one was what? आदेशः अत्र आदेशः। पश्यतु अकार आदेशः। इकारयोः स्थाने एकारः अस्ति हा अतः पूर्वभागे हा अकारः अस्ति इकारः अस्ति परन्तु उत्तरभागे अकारः नास्ति इकारः अपि नास्ति स्थाने किम् अभवत् किम् आगतम् एकारः ओके आम्, आम्। आदेशः। ओके इदानीं अस्माकं श्लोकः अस्ति न मामका प्रथमश्लोके एव अस्ति न पाण्डवाश्चैव समवेता युयुत्सवः ओके तदेव वयं स्वीकुर्मः समवेता यदा अहं पदविच्छेदं करोमि चेत् अत्र युयुत्सवः ओके अत्र किम् अभवत् पश्यन्तु एतत् बहु झटिति अवगन्तुं शक्नुमः कस्य लोपः। पर्यायः ये प्रीति प्रीति विसर्ग ओ नमस्ते हा विसर्गस्य लोपः अभवत् प्रथमभागे अथवा पूर्वभागे विसर्गः नास्ति उत्तरभागे विसर्गः आगतः ओके अतः अत्र किं कार्यं कृतं लोपकार्यं लोपकार्यं एकम् अस्ति लोपकार्यम् अन्यम् अस्ति आदेशः तृतीयम् आगमः ओके इतोपि एकम् अस्ति तस्य नाम अस्ति प्रकृतिभावः इत्युक्ते किमपि परिवर्तनं न अभवत् परिवर्तनस्य किं कंडीशन्स सन्ति परन्तु परिवर्तनं न कृतं तदस्ति प्रकृतिभावः तस्मिन् विषये अनन्तरं पश्यामः कारणम् एतत् इम्पोर्टेण्ट् ओके महत्वपूर्णम् अस्ति अतः एतस्य नामानि एते नामानि मनसि स्थापयन्तु ओके इतोपि एकम् उदाहरणम् अहं दर्शयामि लोपविषये श्लोके तो अस्ति त इमे श्लोकस्य क्रमाङ्कः अहं न लिखितवती स्वीकुर्वन्तु त इमे अत्र स्टेप बाय स्टेप I show you ते इमे कस्य अभवत् त इमे अनन्तरं त इमे स्टेप त्रयम् अस्ति अत्र ते इमे
एकार इकारयोः स्थाने यकारः ऐकारः आगच्छति। किं यान्तवान्तादेश सन्धि कृतं न? आम्। एकार ए ऐ अनन्तरं यदा अच् आगच्छति, अच् इत्युक्ते स्वरः आगच्छति, तत्र तु मेलनं भवति। ऐ आव् आव्। ऐ आय् आव् आव् एवं। अतः यदा अहं एतत् अनन्तरम् आगतं, सो ए स्थाने ऐ, तो इकार यकारयोः यि, अत्र तु टे अस्ति, तकार एकार। सम्यक्तया अहं न लिखितवती, परन्तु can you make your camera little up? अस्तु अस्तु। ओके Yes. ओके, स्टेप बाय लिखितव्यं वा? ते इमे तकार एकार, अनन्तरम् इकार मे। अत्र मम किमपि कार्यं नास्ति। एतस्य स्थाने किम् आगच्छति? एकारस्य स्थाने ऐ आगच्छति। सत्यं? स्मरणे आगच्छति किञ्चित् किञ्चित्? आमाम्। इदानीं तकार अकारयोः पूर्णतकार जयन्ती गुणिताक्षरं। यकार इकारयोः किं भविष्यति? यि। इदानीम् अहम् अत्र न पश्यामि, ओके, कारणं सुलभं भवति। यदा इमे अहं तत्र एव स्थापयामि। अतः मम हस्ते किम् अस्ति? ओ ऐ त अनन्तरं यकारः अस्ति, अनन्तरम् इमे। परन्तु उत्तरं मम किम् अस्ति? त इमे। यकारं गतम्। तदपि लोपः एव। ओके, एतस्यापि यकारस्यापि वयं लोपकार्यं कृतवन्तः। अतः केवलं विसर्गस्य लोपः न भवति। ओके, अन्य अक्षराः अपि लोपकार्ये आगच्छन्ति। ओके, अवगतं यावत् पर्यन्तं? ओके, इदानीं आदेश आगमलोप समयः अस्ति। ओके, गच्छन् अस्ति, तत्र गच्छन् अस्ति, अत्र किम् अभवत्? अत्र एतद् व्यञ्जनम् अस्ति वा स्वरः? व्यञ्जनं। स्वरः वा व्यञ्जनं? स्वरः। ओके, अतः यत्र कुत्रापि न्यूनातिन्यूनम् एकं व्यञ्जनम् अस्ति, तत्र व्यञ्जनसन्धि इति उच्यते। अवगतम्? इदानीम् अन्य उदाहरणद्वयं वयं दृष्टवन्तः। पाण्डवाः च, पाण्डवाः च, अत्र वयं किं
कृतवन्तः पाण्ड वाश्च एवं लिखितवन्तः। अत्र किम् अस्ति, विसर्गस्य अनन्तरं यत्किमपि आगच्छति समस्या नास्ति, परन्तु विसर्गः अस्ति, अतः एतस्य नाम अस्ति विसर्गसन्धि। ओके, विसर्गसन्धि। यत् विसर्गस्य स्थाने वा विसर्गस्य परिवर्तनं भवति वा लोपः भवति, तत्र अस्ति विसर्गसन्धि। ओके, अन्य किम् अस्ति, नर प्लस इन्द्रः। नर इन्द्रः न रेन्द्रः। ओके, अत्र अन्तिम अक्षरं किम् अस्ति, अकार अकार। अकार स्वर अस्ति वा व्यञ्जनम् अस्ति? स्वर इकार, इकार स्वरः अस्ति वा व्यञ्जनम् अस्ति? अतः द्वयोः स्थाने स्वराः एव सन्ति चेत् स्वरसन्धि। ओके, स्वरसन्धि। अतः सन्धि विषये how many types of sandhi we know now? स्वरसन्धि, व्यञ्जनसन्धि, व्यञ्जनसन्धि, विसर्गसन्धि, लोपसन्धि। न विसर्गसन्धि। विसर्ग स्वर विसर्गसन्धि। स्वरसन्धि, व्यञ्जनसन्धि, विसर्गसन्धि इति नामत्रयं वयं दृष्टवन्तः। ओके, बोर्ड सम्यक्तया दृश्यते? इदानीं सन्धि। सन्धि, स्वर, स्वरसन्धि, व्यञ्जनसन्धि, विसर्गसन्धि। अतः सन्धि विषये स्वरसन्धि सन्ति, व्यञ्जनसन्धि सन्ति, विसर्गसन्धि सन्ति। अत्रापि वेरैटीस् सन्ति। स्वरसन्धि विषये अग्रिमवर्गे पुनः पश्यामः। ओके, रिविजन् कृत्वा आगच्छन्तु। अनन्तरं कथं सन्धि अस्ति वा न, एतस्य निर्णयं कथं कुर्मः? वर्णविच्छेदनं कृत्वा आगमः, आदेशः, लोपः अथवा लोपः। एनीवन यदा वयं पश्यामः तदा वक्तुं शक्नुमः सन्धिकार्यम् अभवत् इति। ओके, एकम् उदाहरणं स्वीकुर्मः। ओके, तृतीयोऽध्यायस्य 21 श्लोकः। तृतीयोऽध्यायस्य 21 श्लोकः। 21 अस्ति हस्ते भगवद्गीता? उमाजी वर्गः अस्ति? ओके, 21 श्लोकः। एकपि वर्गः सन्ति। You said it doesn't change. Yeah, who's telling what? किं पुस्तकं महोदय दृश्यते?
भगवद्गीता अस्तु स्टैंडर्ड रेफरेंस फॉर सन्धि यत्किमपि श्लोकं स्वीकरोतु सन्धि अस्ति एव ओके इदानीं श्लोकं पठामि पदच्छेदमपि करिष्यामि भवन्तः सम्यक्तया श्रुत्वा वदन्तु सन्धि अभवत् वा न प्रथमं द्वितीयं स्वरसन्धि व्यञ्जनसन्धि वा विसर्गसन्धि अभवत् अनन्तरं तत्र आगमः अस्ति आदेशः अस्ति वा लोपः अस्ति एतस्य निर्णयं करणीयम् ओके Which अवगतम्? chapter is this 120 from? 321. Third chapter Mahodaya, you Shloka mentioned number one more 21. sandhi. Okay, chapter 3. chapter 3 shloka number Shloka 21 21. that's what I have written and kept Oh, 20. okay अतः अत्र किमस्ति यद्यदाचरति श्रेष्ठ तत्तदेवेतरो जन स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते ओके Chapter. ओके इदानीं पदच्छेदं यत् यत् आचरति अत्र किमस्ति ओके यत् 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 आचरति अत्र पश्यन्तु तत्र किं लिखितं पुस्तके अस्ति द्रष्टुं शक्नुमः अत्र पदच्छेदं किम् अस्ति यत् यत् आचरति कम ऑन अभी किसका टर्न है रुक्मिणी इज द सेम ना ओके फाइन प्रीति सरस्वती सरस्वती अत्र सन्धि अस्ति वा नास्ति प्रथम कार्यं सन्धि नास्ति महोदय सन्धि नास्ति यद्यत् okay 1 minute I have yadyadacharati you can see the board okay yadyadacharati now if this here I split it it is okay yeah it's just another way of writing this here and this are same okay? So go from here forget this because this is kimasti font okay I have given you what it is idanim pashyatu yadyadacharati yat yat acharati Mahodaya, one da is missing. the next one we will go to another person okay yeah yakara yakara akara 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 yakara yakara akara akara takara takara तावत् पर्यन्तं पर्याप्तम् अत्र किम् अस्ति यकार अकार दकार दकार अतः तकार अत्र अस्ति दकार अत्र अस्ति यकार यकार भगिनी तत्र यद्यत् आचरति इति अस्ति Mahodaya, one da is missing. yeah I have made a mistake One da is missing there. One dakara is missing. Yeah, one dakara is missing. Dacharati And yadyacharati. Yadyacharati. correct now Yadyacharati. okay Yad. okay now Yes. Yes. I am on Saraswati so yakara akara dakara yakara akara takara takara there is a difference तदनन्तरं यकार अकार अकार तावत् पर्यन्तं पश्यतु इदानीं निर्णयं कर्तव्यं किं किं कार्यद्वयम् अस्ति एकं तु अस्ति विच् सन्धि स्वरसन्धि व्यञ्जनसन्धि वा विसर्गसन्धि
तत्र व्यञ्जनसन्धि व्यञ्जनसन्धि किमर्थं व्यञ्जनसन्धि? तत्र तकार अस्ति, तकार इस् अ व्यञ्जन अक्षर. तकारः व्यञ्जनम् अस्ति, अतः व्यञ्जनसन्धि. सरलम्. इदानीम् आदेशः अस्ति, आगमः अस्ति वा लोपः अस्ति? आदेशः तकार दकारः अभवत्. तकारस्य स्थाने दकारः आगतम्. अतः परिवर्तनं कथम् अभवत्? एकस्य स्थाने अन्यः आगच्छति. इत्युक्ते शत्रु. Kick out one, I come and sit. Okay? शत्रुकार्यं करोति. शत्रुकार्यं करोति चेत् आगमः आदेशः. ओके. मित्रकार्यम् अस्ति चेत् आगमः. I also come. I'm guest. Okay? आगमः कस्यापि किं कष्टं न ददाति. कुत्रापि कष्टं न ददाति. अतः मित्रता तत्र अस्ति. अत्र शत्रुता अस्ति. ओके? Kick out तकार दकार आगच्छति तस्य. इदानीं who is next? सुनीता उक्तवती वा? आं महोदय. भवती उक्तवती. कस्य पर्यायः न आगतं यावत् पर्यन्तं? All of you all have spoken? Okay. Lalita, you have spoken? No, na Mahodaya. Vaktavayam na. At least once you have to open your mouth in my class. I'll not allow otherwise. Idanim pashyatu. Yad atra to samadhanam samaptam. Idanim atra pashyatu. Yad acharati. Yad acharati. Vadatu. Yakara, akara, yatacharati. Yakara, akara, takara, akara. Okay. Atra? Yakara, akara, dakara, dakara, acharati. Akara. Okay. अतः ओरिजिनली तकार आकार परिवर्तित्य दकार आकार. इदानीं संधि नाम किं? स्वरसंधि, व्यञ्जनसन्धि, विसर्गसन्धि. सेम व्यञ्जनसन्धि. आदेश आगम लोप. आदेशः किमर्थं? takara instead of takara dakara. तकारस्य स्थाने दकारः आगतम्. Okay. Clear so far? Doubts? Okay. श्रेष्ठतरस्त देवेतरो. अरे इसका क्या करने का है? Let us see what we can do with this. Oh, sorry. Time up, na? Okay. Either we'll continue next time, athva your tutorial samaye kurmaha. Okay? Okay. Begin, Parantu tutorial samaye, some of them may not come. You can't take extra. Okay, agrima varge kurmaha na. Aham kim karishyami. एकं तो मम मनसि अस्ति अस्माकं वर्गस्य वाट्सएप ग्रुप कर्तव्यं वा न तत्र अहं श्लोकस्य क्रमाङ्कः अथवा यत् किमपि चैलेंजिंग अस्ति तस्मिन् विषये स्थापयितुं शक्नोमि. भवन्तः तत्र तस्य उपरि चिन्तनं कृत्वा वा कार्यं कृत्वा वर्गे आगन्तुं शक्नुवन्ति. WhatsApp group will be good. Yeah. Astu Mahoday. Only morning batch.
Only Only Wednesday us. morning batch. Nah, because see, Parmeshwaran Mahoday might do things differently. That is why. So if I put it in the common batch, they will all get puzzled. Ye kya hai? What is this? We have not done. And then they will go asking Mr. Parmeshwaran, what is this? Karke. So I don't want that to happen. Anil, do you have the list of people for this particular group? Yes, Mahodaya. अतः वयमेकं वाट्सप् ग्रूप् निर्माणं कृत्वा मां सूचयतु तदनन्तरम् अहं or alternatively there's another thing email only last Wednesday group ka email that also is possible. WhatsApp is better, Mahodaya. WhatsApp is the best. Okay, fine. ठीक है. So we'll make the WhatsApp group only for Wednesday morning batch. Yeah. Itu, what is it? Bhagini, so your tutorial will be Abhyasa Varga will be on Mondays. Really? Okay. No, that's what I'm asking. Because they have given No, two we timings. don't know. There's very confusion. I'm still in the process All of are same learning. name and very confusing. I'll clarify. So the Abhyasa Varga are common. There is no Abhyasa Varga for this class or that class. They are general Abhyasa Varga. Anyone can attend any Abhyasa Varga. Yeah. So this WhatsApp group will probably help us from class point of view, what we have done and how we can sort of, work our brains for that particular class topic, what we have done. Okay. Agreed? Now what I'm telling you all what I'm going to give you all in the WhatsApp group once it is formed. I'll give you all shloka number. All of you all have Bhagavad Gita. Anybody doesn't have? Everybody has? Not this Somebody does book, not but some have. other book. We I have have. this book. Google Master will give you. Okay. Any book it is also available online, Mahodaya. That's what I said. If you don't have, Google will give you. Okay. And you don't even need to download it. You just look at the shloka numbers, which I'm telling you, look at the shloka and do your analysis. Finish. Now what you're going to do, I'll give you the shloka number, which means first number will be chapter, second number will be shloka. Okay. So chapter dot shloka. That's the way the numbers are written where Bhagavad Gita is concerned. Just like how we did here, you will first identify the whether it is a Swara Sandhi, Vyanjana Sandhi or Visarga Sandhi. Identify that and then identify whether it is a Agamaha, Adeshaha or Lopaha. That's it. So you will have the shloka, Padachedam. Okay, Padachedam, I think I'll have to do it and give you all. I can't expect you all to do the Padachedam. Okay. That is why I wanted the Anil, you know what I'll do? I will send you as an email with the Padachedam. We will try, You Mahodaya. put it in the WhatsApp. We will try Padacheda also. try Mahodaya. do Padachedam. Actually, we have done Padachedam in the prior Parichaya exam. We may do mistakes, Mahodaya, but that's okay. We will try. Okay, fine. Okay, so I'll give only shloka number, huh? Yes. Will do? Challenge. Huh? Challenge. Okay. Huh? We'll Next post time on the we can correct it. WhatsApp Don't group worry before about doing that. it. Huh? Next time we can correct it. Done? Chalo. Mahodaya. Purnamada, Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate. Om Shanti Shanti Shanti. Dhanyavadaha. Dhanyavada, Mahodaya. Dhanyavada.